श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण हृषीकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्री विष्णु स्तोत्रम्। नमस्ते वासुदेवाय सर्वलोकैकसाक्षिणे जगद्बीजस्वरूपाय पूर्णाय निभृतात्मने हरये वासुकिस्थाय श्वेतद्वीपनिवासिने हंसाय मत्स्यरूपाय वाराहतनुधारिणे नृसिंहाय ध्रुवेज्याय सांख्ययोगेश्वराय च चतुःसनाय कूर्माय पृथवे स्वसुखात्मने नाभेयाय जगद्धात्रे विधात्रेऽन्तकराय च भार्गवेन्द्राय रामाय राघवाय पराय च कृष्णाय वेदकर्त्रे च बुद्धकल्कीस्वरूपिणे चतुर्व्यूहाय वेद्याय ध्येयाय परमात्मने नरनारायणाख्याय शिपिविष्टाय विष्णवे ऋतधाम्ने विधाम्ने च सुपर्णाय स्वरोचिषे ऋभवे सुव्रताख्याय सुधाम्ने चाजिताय च विश्वरूपाय विश्वाय सृष्टिस्थित्यन्तकारिणे यज्ञाय यज्ञभोक्ते च स्थविष्ठायाणवेर्थिने आदित्यसोमनेत्राय सह ओजोबलाय च ईज्याय साक्षिणेजाय बहुशीर्षाङ्घ्रिबाहवे श्रीसाय श्रीनिवासाय भक्तवश्याय सारङ्गिणे अष्टप्रकृत्यधीशाय ब्रह्मणेऽनन्तशक्तये बृहदारण्यवेद्याय हृषीकेशाय वेधसे पुण्डरीकानिभाक्ष्याय क्षेत्रज्ञाय विभासिने गोविन्दाय जगत्कर्त्रे जगन्नाथाय योगिने सत्याय सत्यसन्धाय वैकुण्ठायाच्युताय च अधोक्षजाय धर्माय वामनाय त्रिधातवे घृतार्चिषे विष्णवे तेनन्ताय कपिलाय च विरिञ्चये त्रिकाकुदे ऋग्यजुःसामरूपिणे एकशृङ्गाय च शुचि स्रवसे शास्त्रयोनये। वृषाकपयऋद्धाय प्रभवे विश्वकर्मणे भूर्भुवः स्वः स्वरूपाय दैत्यग्ने निर्गुणाय च निरञ्जनाय नित्याय ह्यव्ययायाक्षराय च नमस्ते पाहि मामीश शरणागतवत्सल। इति स्तुतः स भगवान् शङ्खचक्रगदाधरः आरणेयमुवाचेदं भृशं प्रणतवत्सलः। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण हृषीकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्री विष्णु स्तोत्रम्। नमस्ते वासुदेवाय सर्वलोकैकसाक्षिणे जगद्बीजस्वरूपाय पूर्णाय निभृतात्मने हरये वासुकिस्थाय श्वेतद्वीपनिवासिने हंसाय मत्स्यरूपाय वाराहतनुधारिणे नृसिंहाय ध्रुवेज्याय सांख्ययोगेश्वराय च चतुःसनाय कूर्माय पृथवे स्वसुखात्मने नाभेयाय जगद्धात्रे विधात्रेऽन्तकराय च भार्गवेन्द्राय रामाय राघवाय पराय च कृष्णाय वेदकर्त्रे च बुद्धकल्किस्वरूपिणे चतुर्व्यूहाय वेद्याय ध्येयाय परमात्मने नरनारायणाख्याय शिपिविष्टाय विष्णवे ऋतधाम्ने विधाम्ने च सुपर्णाय स्वरोचिषे ऋभवे सुव्रताख्याय सुधाम्ने चाजिताय च विश्वरूपाय विश्वाय सृष्टिस्थित्यन्तकारिणे यज्ञाय यज्ञभोक्ते च स्थविष्ठायाणवेर्थिने आदित्यसोमनेत्राय सह ओजोबलाय च ईज्याय साक्षिणेजाय बहुशीर्षाङ्घ्रिबाहवे श्रीसाय श्रीनिवासाय भक्तवश्याय सारङ्गिणे अष्टप्रकृत्यधीशाय ब्रह्मणेऽनन्तशक्तये बृहदारण्यवेद्याय हृषीकेशाय वेधसे पुण्डरीकानिभाक्ष्याय क्षेत्रज्ञाय विभासिने गोविन्दाय जगत्कर्त्रे जगन्नाथाय योगिने। सत्याय सत्यसन्धाय वैकुण्ठाय च्युताय च अधोक्षजाय धर्माय वामनाय त्रिधातवे घृतार्चिषे विष्णवे तेनन्ताय कपिलाय च विरिञ्चये त्रिकाकुदे ऋग्यजुःसामरूपिणे एकशृङ्गाय च शुचि स्रवसे शास्त्रयोनये वृषाकपयऋद्धाय प्रभवे विश्वकर्मणे भूर्भुवः स्वः स्वरूपाय दैत्यग्ने निर्गुणाय च निरञ्जनाय नित्याय ह्यव्ययायाक्षराय च नमस्ते पाहि मामीश शरणागतवत्सल। इति स्तुतः स भगवान् शङ्खचक्रगदाधरः आरणेयमुवाचेदं भृशं प्रणतवत्सलः।